श्री अरुणाचलाष्टकम् दर्शनादभ्रसदसि जननात् कमलालये काश्यां तु मरणान्मुक्तिः स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलं तरुणेन्दुजटामौलिं स्मरणादरुणाचलम् समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलम् काञ्चनप्रतिमाभासं वाञ्छितार्थफलप्रदं मां च रक्षसुराध्यक्षं स्मरणादरुणाचलम् बद्धचन्द्रजटाजूटम् अर्धनारीकळेबरम् वर्धमानदयाम्भोधिं स्मरणादरुणाचलम् काञ्चनप्रतिमाभासं सूर्यकोटिसमप्रभम् बद्धव्याघ्रपुरीध्यानं स्मरणादरुणाचलम् शिक्षयाखिल देवारी भक्षितक्ष्वेलकन्धरम् रक्षयाखिल भक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्तम् इष्टकामफलप्रदम् शिष्टभक्तिसमायुक्तान् स्मरणादरुणाचलम् विनायकसुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलम् मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजैः इन्द्रादिपूजितां देवीं स्मरणादरुणाचलम् सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम् इति श्री अरुणाचल अष्टकम्।